स्थिरैरङ्गैस्तुष्टुवांसस्तनूभिर्यशीमहि देवहितं यदायुः स्वाहा ॐ तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत् पश्येम शरदः शतं जीवेम शरदः शतं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः स्याम शरदः शतं भूयश्च शरदः शतात् स्वाहा ॐ आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां वाक्यज्ञेन कल्पतां शत्रुः यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां ब्रह्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां सोमश्चैश्च ऋक्च साम च बृहच्च रथन्तरं च स्वर्देवा कर्मामृता अभूम प्रजापति प्रजा अभूमवे स्वाहा ॐ यस्मान्मातिष्ठाश्मा भवतु ते तनुः कृण्वन्तु विश्वे देवा आयुष्ये शरदः शतं स्वाहा ॐ शतं जीव शरदो वर्धमानः शतं हेमन्तान् शतमुपसन्तान् शतमिन्द्राग्नि सविता बृहस्पतिः शतायुषा हविषा हर्षमेधम् स्वाहा त्रायुषं जमदग्ने कश्यपस्य त्रायुषं यद्देवे सुत्रायुषं तन्नो सुत्रायुषं स्वाहा ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो